सप्तपञ्चाशः सर्गः। स चन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं तिष्यश्रवणकादम्बमभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितम् वातसङ्घातजातोर्मिचन्द्रांशुशिशिराम्बुमत् भुजङ्गयक्षगन्धर्वप्रबुद्धकमलोत्पलं हनूमान्मारुतगतिर्महानौरिवसागरम् अपारमपरिश्रान्तः पुप्लुवे गगनार्णवम् ग्रसमान इवाकाशं ताराधिपमिवोल्लिखन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलं मारुतस्यात्मजः श्रीमान् कपिर्व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च हरितारुणवर्णानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्क्रामंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रघनापन्नगोचरो धवलाम्बरः दृश्यादृश्यतनुर्वीरस्तदा चन्द्रायतेऽम्बरे तार्क्ष्यायमाणो गगने बभासे वायुनन्दनः दारयन्मेघबृन्दानि निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलान्नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा बलङ्घोरं वैदेहीमभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् ज्यामुक्त इव नाराचो महावेगोऽभ्युपागतः स किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननादहरिपुङ्गवः सपूरयामास कपिर्दिशो दशसमन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतन्देशमनुप्राप्तः सुहृद्दर्शनलालसः ननादहरिशार्दूलो लाङ्गूलञ्चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णचरिते पथे फलतीवास्य घोषेण गगनं सार्कमण्डलं ये तु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्ठिताः शूरा वायुपुत्रदिदृक्षवः महतो वातनुन्नस्य तोयदस्येव गर्जितं शुश्रुवुस्ते तदाघोषमूरुवेगं हनूमतः ते दीनमनसः सर्वे शुश्रुवुः काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुरुत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवान् स हरिश्रेष्ठः प्रीतिसंहृष्टमानसः उपामन्त्र्य हरीन् सर्वानिदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान्नात्र संशयः न ह्यस्याकृतकार्यस्य नाद एवं विधो भवेत्
तस्य बाहुरुवेगञ्च निनादञ्च महात्मनः निशम्य हरयो हृष्टाः समुत्पेतुस्ततस्ततः तेन गाग्रान्नगाग्राणि शिखराच्छिखराणि च प्रहृष्टाः समपद्यन्त हनुमन्तं दिदृक्षवः ते प्रीताः पादपाग्रेषु गृह्य शाखाः सुपुष्पिताः वासांसीव प्रशाखाश्च समाविध्यन्त वानराः गिरिगह्वरसंलीनो यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तमभ्रघनसङ्काशमापतन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्थुः प्राञ्जलयस्तदा ततस्तु वेगवांस्तस्य गिरेर्गिरिनिभः कपिः निपपात महेन्द्रस्य शिखरे पादपाकुले हर्षेणापूर्यमाणोऽसौ रम्ये पर्वतनिर्झरे छिन्नपक्ष इवाकाशात् पपात धरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे तमरोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजम् हनुमांस्तु गुरून् वृद्धान् जाम्बवत्प्रमुखांस्तदा कुमारमङ्गदं चैव सोवन्दत महाकपिः सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः दृष्टासीतेति विक्रान्तः संक्षेपेण न्यवेदयत् निशसाद च हस्तेन गृहीत्वा वालिनः सुतं रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीत् हृष्टस्तदा तान् वानरर्षभान् अशोकवनिकासंस्था दृष्टा सा जनकात्मजा रक्ष्यमाणा सुघोराभिः राक्षसीभिरनिन्दिता एकवेणीधरा बाला रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिनाकृशा ततो दृष्टेति वचनं महार्थममृतोपमं निशम्य मारुतेः सर्वे मुदिता वानराभवन् क्ष्वेलन्त्यन्ये नदन्त्यन्ये गर्जन्त्यन्ये महाबलाः चक्रुः किल किलामन्ये प्रतिगर्जन्ति चापरे केचिदुच्छ्रितलाङ्गूलाः प्रहृष्टाः कपिकुञ्जराः अञ्चितायतदीर्घाणि लाङ्गूलानि प्रविव्यधुः अपरे च हनूमन्तं वानरावारणोपमम् आप्लुत्य गिरिशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनूमन्तमङ्गदस्तमथाब्रवीत् सर्वेषां हरिवीराणां मध्ये वचनमुत्तमम् सत्त्वे वीर्ये न ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः अहो स्वामिनि ते भक्तिरहो वीर्यमहो धृतिः दिष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्षति काकुत्स्थः शोकं सीतावियोगजम् ततोऽङ्गदं हनूमन्तं
जाम्बवन्तं च वानराः परिवार्य प्रमुदिता भेजिरे विपुलाः शिलाः श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्काया सीताया रावणस्य च तस्थुः प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना तथाङ्गदेनाङ्गदबद्धबाहुना मुदा तदाध्यासितमुन्नतं महन्महीधराग्रं ज्वलितं श्रियाभवत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 57 सर्गः। 58 सर्गः। ततस्तस्य गिरेः शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयो जग्मुरुत्तमां तन्ततः प्रीतिसंहृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तमपृच्छदनिलात्मजं कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे श्रुतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम् यश्चार्थस्तत्र वक्तव्यो गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवतां महेन्द्राग्रात् क्षमाप्लुतः उदधेर्दक्षिणं पारं काङ्क्षमाणः समाहितः गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवत् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं पन्थानमावृत्य मेने विघ्नं च तन्नगम् उपसङ्गम्य तन्दिव्यं काञ्चनन्नगसत्तमं कृता मे मनसा बुद्धिर्भेत्तव्योऽयं मयेति च प्रहतं च मया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं व्यशीर्यतसहस्रधा व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः पुत्रेति मधुरावाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सखायं मातरिश्वनः मैनाकमिति विख्यातं निवसन्तं महोदधौ पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः छन्दतः पृथिवीं चेरुर्बाधमानाः समन्ततः श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः चिच्छेद भगवान् पक्षान् वज्रेणैषान् सहस्रशः अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे रामस्य च मया साह्ये वर्तितव्यमरिन्दम रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः
एतच्छ्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेद्य तु गिरेरुद्यतञ्च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता शरीरेण महाशैलः शैलेन च महोदधौ उत्तमं जवमास्थाय शेषं पन्थानमास्थितः ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथे ततः पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं मामभाषत मम भक्षः प्रदिष्टस्त्वममरैर्हरिसत्तम अतस्त्वां भक्षयिष्यामि विहितस्त्वञ्चिरस्य मे एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः विवर्णवदनो भूत्वा वाक्यञ्चेदमुदीरयम् रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीता हृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेषवरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणानुरूपञ्च व्यादितञ्च मुखन्तया तद्दृष्ट्वा व्यादितञ्चास्यं ह्रस्वं ह्यकरवन् वपुः तस्मिन्मुहूर्ते च पुनर्बभूवाङ्गुष्ठमात्रकः अभिपत्याशु तद्वक्त्रं निर्गतोऽहं ततः क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्विति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छायामि निगृहीता च न च पश्यामि किञ्चन सोऽहं विहतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मेऽपहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गगने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधोभागे न मे दृष्टिः शोचतापातिता मया ततोर्द्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनम् क्वासि गन्ता महाकाय क्षुधिताया ममेप्सितः भक्षः प्रीणय मे देहं चिरमाहारवर्जितं बाढमित्येव तां वाणीं प्रत्यगृह्णामहं ततः अस्य प्रमाणादधिकं
तस्याः कायमपूरयम्। तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे, न च मां साधु बुबुधे मम वा विकृतं कृतं। ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं। सा विसृष्टभुजा भीमा पपातलवणाम्भसि, मया पर्वतसङ्काशा निकृत्तहृदया सती। शृणोमि खगतानां च सिद्धानां चारणैः सह, राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता। तां हत्वा पुनरेवाहं कृत्यमात्ययिकं स्मरन्, गत्वा च महदध्वानं पश्यामि नगमण्डितम्। दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी, अस्तन्दिनकरे याते रक्षसान्निलयं पुरं। प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः, तत्र प्रविशतश्चापि कल्पान्तघनसन्निभा। अट्टहासं विमुञ्चन्ति नारी काप्युत्थिता पुरः, जिघांसन्ति ततस्तान्तु ज्वलदग्निशिरोरुहां। सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां, प्रदोषकाले प्रविशन् भीतया हन्तयोदितः। अहं लङ्कापुरीवीर निर्जिता विक्रमेण ते, यस्मात्तस्माद्विजेतासि सर्वरक्षांस्यशेषतः। तत्राहं सर्वरात्रन्तु विचिन्वञ्जनकात्मजां, रावणान्तः पुरगतो न चापश्यन् सुमध्यमाम्। ततः सीतामपश्यन्स्तु रावणस्य निवेशने, शोकसागरमासाद्य न पारमुपलक्षये। शोचता च मया दृष्टं प्राकारेण समावृतं, काञ्चनेन विकृष्टेन गृहोपवनमुत्तमम्। सप्राकारमवप्लुत्य पश्यामि बहुपादपम्, अशोकवनिका मध्ये शिंशुपापादपो महान्। तमारुह्य च पश्यामि काञ्चनं कदलीवनम्, अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीं। श्यामां कमलपत्राक्षीमुपवासकृशाननां, तदेकवासः संवीतां रजोध्वस्तशिरोरुहां। शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां, राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां। मांसशोणितभक्षाभिर्व्याघ्रीभिर्हरिणीमिव, सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः। एकवेणीधरादीना भर्तृचिन्तापरायणा, भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे। रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया, कथञ्चिन्मृगशावाक्षी तूर्णमासादिता मया। तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं, तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः। ततो हलहलाशब्दं काञ्चीनूपुरमिश्रितं, शृणोम्यधिकगम्भीरं रावणस्य निवेशने। ततोऽहं परमोद्विग्नः स्वन्द्रूपं प्रत्यसंहरम्, अहं तु शिंशुपावृक्षे
पक्षीवगहने स्थितः। ततो रावणदाराश्च रावणश्च महाबलः तन्देशं समनुप्राप्ता यत्र सीता भवत्स्थिता। तन्दृष्ट्वाथ वरारोह सीता रक्षो गणेश्वरं सङ्कुच्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च। वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं। तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्चिराः प्रपतितो बहुमन्यस्व मामिति। यदि चेत्त्वं तु दर्पान्मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव। एतच्छ्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमम्। राक्षसाधमः रामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्नुषान् दशरथस्य च। अवाच्यं वदतो जिह्वा कथं न पतिता तव। किञ्चिद्वीर्यं तवानार्य यो मां भर्तुरसन्निधौ अपहृत्या गतः पाप तेनादृष्टो महात्मना। न त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे यज्ञीयः सत्यवादी च रणश्लाघी च राघवः। जानक्या परुषं वाक्यमेवमुक्तो दशाननः जज्वालसहसा कोपाच्चितास्थ इव पावकः। विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाहाकृतं तदा। स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरा मन्दोदरी नाम तया सप्रतिषेधितः। उक्तश्च मधुरां वाणीं तया समदनार्दितः सीतया तव किं कार्यं महेन्द्रसमविक्रमः। देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रमस्वेह सीतया किं करिष्यसि। ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्य सहसानीतो भवनं स्वन्निशाचरः। याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतान्निर्भर्त्सयामासुर्वाक्यैः क्रूरैः सुदारुणैः। तृणवद्भाषितं तासां गणयामास जानकी तर्जितं च तदा तासां सीतां प्राप्य निरर्थकं। वृथा गर्जितनिश्चेष्टा राक्षस्यः पिशिताशनाः रावणाय शशंसुस्ताः सीता व्यवसितं महत्। ततस्ताः सहिताः सर्वा निहताशानिरुद्यमाः परिक्षिप्य समन्तात्तां निद्रावशमुपागताः। तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशुशोच सुदुःखिता। तासां मध्यात् समुत्थाय त्रिजटावाक्यमब्रवीत्। आत्मानं खादत क्षिप्रं न सीता विनशिष्यति। जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च। स्वप्नो ह्यद्य मया दृष्टो
दारुणो रोमहर्षणः रक्षसाञ्च विनाशाय भर्तुरस्याजयाय च अलमस्मात् परित्रातुं राघवाद्राक्षसीगणम् अभियाचामवैदेहीमेतद्धि मम रोचते यस्या ह्येवं विधः स्वप्नो दुःखितायाः प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमम् प्रणिपातप्रसन्ना हि मैथिलीजनकात्मजा ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यं भवेयं शरणं हि वः ताञ्चाहन्तादृशीं दृष्ट्वा सीताया दारुणान् दशां चिन्तयामास विश्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वङ्केन कथञ्चेह प्राप्तो वानरपुङ्गवः काचरामेण ते प्रीतिस्तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्यहमप्यब्रुवं वचः देवि रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथिः स्वयम् अङ्गुलीयमभिज्ञानमदात्तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवि किङ्करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मान्नयत्विति प्रणम्य शिरसा देवी महमार्यामनिन्दिताम् राघवस्य मनोह्लादमभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येन महाबाहो रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोहा मणिप्रवरमद्भुतं प्रायच्छत्परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्राममिहाभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरावुपेयातान् तथा कुरु यद्यन्यथा भवेदेतद्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्स्थो म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरम् ततो वर्धतमेकायस्तदा पर्वतसन्निभः युद्धकाङ्क्षी वनन्तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजं
प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः। मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाया च चक्षिरे। राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबल। दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथा सौविलयं व्रजेत्। तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा भृशदुर्जयाः राक्षसाः किङ्करा नाम रावणस्य मनोनुगाः। तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेण निषूदितं। तेषां तु हतशेषा ये ते गत्वा लघुविक्रमाः। निहतं च महत्सैन्यं रावणाया च चक्षिरे। ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्रस्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः। ललामभूतो लङ्कायाः स च विध्वंसितो मया। ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः। तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगम्। तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः। परिघेणैव तान् सर्वान् नयामि यमसादनं। मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः। तानहं सैन्यान् वै सर्वानेवाभ्यसूदयम्। ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः। तन्तुमन्दोदरीपुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान्। चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयम्। तमक्षमागतं भग्नं निशम्य सदशाननः। तत इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेशसुसंक्रुद्धो बलिनं युद्धदुर्मदं। तच्चाप्यहं बलं सर्वं तञ्च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमम्। महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः। सोऽविषह्यं हि मां बुद्ध्वा स्वसैन्यं चावमर्दितं। ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्चातिवेगतः। रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः। रावणस्य समीपञ्च गृहीत्वा मामुपानयन्। दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना। पृष्टश्च लङ्कागमनं राक्षसानां च तं वधम्। तत्सर्वं च मया तत्र सीतार्थमिति जल्पितम्। अस्याहं दर्शनाकाङ्क्षी
प्राप्तस्त्वद्भवनं विभो। मारुतस्यौरसः पुत्रो वानरो हनुमानहम्। रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं। सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः। सुग्रीवश्च महातेजाः सत्त्वाङ्कुशलमब्रवीत्। धर्मार्थकामसहितं हितं पथ्यमुवाच च। वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे। राघवो रणविक्रान्तो मित्रत्वं समुपागतः। तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता। तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया। मया च कथितं तस्मै वालिनश्च वधं प्रति। तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि। वालिना हृतराज्येन सुग्रीवेण सह प्रभुः। चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः। तेन वालिनमुत्पाट्य शरेणैकेन संयुगे। वानराणां महाराजः कृतः सप्लवतां प्रभुः। तस्य साहाय्यमस्माभिः कार्यं सर्वात्मना त्विह। तेन प्रस्थापितस्तुभ्यं समीपमिह धर्मतः। क्षिप्रमानीयतां सीता दीयतां राघवाय च। यावन्न हरयो वीरा विधमन्ति बलं तव। वानराणां प्रभावो हि न केन विदितः पुरा। देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः। इति वानरराजस्त्वामाहेत्यभिहितो मया। मामैक्षत ततः क्रुद्धश्चक्षुषा प्रदहन्निव। तेन वध्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा। मत्प्रभावमविज्ञाय रावणेन दुरात्मना। ततो विभीषणो नाम तस्य भ्राता महामतिः। तेन राक्षसराजोऽसौ याचितो मम कारणात्। नैवं राक्षसशार्दूल त्यज्यतामेष निश्चयः। राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया। दूतवध्या न दृष्टा हि राजशास्त्रेषु राक्षस। दूतेन वेदितव्यं च यथार्थं हितवादिना। सुमहत्यपराधेऽपि दूतस्यातुलविक्रमः। विरूपकरणं दृष्टं न वधोत्सीह शास्त्रतः। विभीषणेनैव मुक्तो रावणः सन्दिदेशतान्। राक्षसानीतदेवास्य लाङ्गूलं दह्यतामिति। ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः। वेष्टितं शणवल्कैश्च जीर्णैः कार्पासजैः पटैः। राक्षसाः सिद्धसन्नाहास्ततस्ते चण्डविक्रमाः। तदा दहन्तमे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः। बद्धस्य बहुभिः पाशैर्यन्त्रितस्य च राक्षसैः। ततस्ते राक्षसाः शूरा बद्धं मामग्निसंवृतम्। अघोषयन् राजमार्गे नगरद्वारमागताः। ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः। विमोचयित्वा तं बन्धं प्रकृतिस्थस्थितः पुनः। आयसं परिघङ्गृह्य तानि रक्षांस्यसूदयम्।
ततस्तन्नगरद्वारं वेगेनाप्लुतवाहनं पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिव प्रजाः। ततो मे ह्यभवत्रासो लङ्कां दग्ध्वा समीक्ष्यतु विनष्टा जानकी व्यक्तं न ह्यदग्धः प्रदृश्यते। लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः। रामस्य हि महत्कार्यं मयेदं वितथीकृतम् इति शोकसमाविष्टश्चिन्तामहमुपागतः। अथाहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयोदन्तभाषिणाम्। ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुताङ्गिरम् अदग्धा जानकीत्येवं निमित्तैश्चोपलक्षिता। दीप्यमाने तुलाङ्गूले नमान् दहति पावकः हृदयं च प्रहृष्टं मे वाताः सुरभिगन्धिनः। तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं हृष्टमानसः। पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया। ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह। राघवस्य प्रभावेण भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम्। एतत्सर्वं मया तत्र यथावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 58 सर्गः। 59तमः सर्गः। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताय मम च प्रवणं मनः। तपसाधारयेल्लोकान् क्रुद्धो वा निर्दहेदपि सर्वथाति प्रवृद्धोऽसौ रावणो राक्षसाधिपः। नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं सा महात्मा कृतागसम्। तस्य तान् स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती। जनकस्यात्मजा कुर्याद् यत्क्रोधकलुषीकृता जाम्बवत्प्रमुखान् सर्वान् अनुज्ञाप्य महाहरीन्। अस्मिन्नेवं गते कार्ये भवतां च निवेदिते न्याय्यं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं। किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः
कृतास्त्रैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वधिष्यामि सहोदरयुतं युधि ब्राह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे सर्वानहं वधिष्यामि हनिष्यामि च राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मे ऋणद्धितं मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणे हन्यात् किं पुनस्तान्निशाचरान् सागरोऽप्यति याद्वेलां मन्दरः प्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनी सर्वराक्षससङ्घानां राक्षसा ये च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतः कपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽपि विशीर्येत किं पुनर्युधि राक्षसाः स देवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं शंसतद्विविधस्य वा अश्विपुत्रौ महाभागावेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे पितामहवरोत्सेकात् परमन्दर्पमास्थितौ अमृतप्राशिनावेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावध्यत्वमतुलमनयोर्दत्तवान् पुरा वरोत्सेकेन मत्तौ च प्रमथ्यमहतीं चमूं सुराणाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेव हि संक्रुद्धौ सवाजिरथकुञ्जरां लङ्कान्नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिकामध्ये रावणस्य दुरात्मनः अधस्ताच्छिंशुपावृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्दरे तदेकवासः संवीता रजोध्वस्ता तथैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरादीना भर्तृचिन्तापरायणा अधशय्या विवर्णाङ्गी
पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चिन्मृगशावाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्थञ्च दर्शिता रामसुग्रीवसख्यञ्च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं समहात्मा कृतागसम् निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गता एवमास्ते महाभाग सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपाद्यताम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 59तमः सर्गः। 60तमः सर्गः। तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषत अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिः राघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिः ख्यातविक्रमैः न हि नः प्लवने कश्चिन्नापि कश्चित् पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः तेष्वेवं हतवीरेषु राक्षसेषु हनूमता किमन्यदत्र कर्तव्यं गृहीत्वा यामजानकीं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्थवदर्थवित् नानेतुं कपिराजेन नैव रामेण धीमता कथञ्चिन्निर्जितान् सीतामस्माभिर्नाभिरोचयेत् राघवो नृपशार्दूलः कुलं व्यपदिशन् स्वकं प्रतिज्ञाय स्वयं राजा सीता विजयमग्रतः सर्वेषां कपिमुख्यानां कथं मिथ्या करिष्यति विफलं कर्म च कृतं भवेत् तुष्टिर्न तस्य च वृथा च दर्शितं वीर्यं भवेद्वानरपुङ्गवाः तस्माद् गच्छाम वै सर्वे यत्र रामः स लक्ष्मणः सुग्रीवश्च महातेजाः कार्यस्यास्य निवेदने न तावदेषामतिरक्षमानो यथा भवान् पश्यति राजपुत्र यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 60तमः सर्गः। 61तमः सर्गः। ततो जाम्बवतो वाक्यमगृह्णन्तवनौकसः अङ्गदप्रमुखा वीरा हनुमांश्च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राद्रिं परित्यज्य पुप्लुवुः प्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः छादयन्त इवाकाशं महाकाया महाबलाः
सभाज्यमानं भूतैस्तमात्मवन्तं महाबलं हनुमन्तं महावेगं वहन्त इव दृष्टिभिः राघवे चार्थनिर्वृत्तिं कर्तुं च परमं यशः समाधाय समृद्धार्थाः कर्मसिद्धिभिरुन्नताः प्रियाख्यानोन्मुखाः सर्वे सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारो निश्चितार्था मनस्विनः प्लवमानाः खमाप्लुत्य ततस्ते काननौकसः नन्दनोपममासे दुर्वनं द्रुमलतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अधृष्यन् सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीर्यः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनः कान्ततमं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारमभ्ययाचन्त मधूनि मधुपिङ्गळाः ततः कुमारस्तान् वृद्धान् जाम्बवत्प्रमुखान् कपीन् अनुमान्य ददौ तेषां विसर्गं मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टा वनौकसः मुदिताः प्रेरिताश्चापि प्रनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचिन्नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचिद् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते द्रुमाद्रुमं केचिदभिद्रवन्ते क्षितौ नगाग्रान् निपतन्ति केचित् महीतलात् केचिदुदीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यः प्रहसन्नुपैति हसन्तमन्यः प्ररुदन्नुपैति रुदन्तमन्यः प्रणदन्नुपैति नदन्तमन्यः प्रणुदन्नुपैति समाकुलं तत्कपिसैन्यमासीन्मधुप्रपानोत्कटसत्त्वचेष्टम् न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तत्परिभक्ष्यमाणं द्रुमांश्च विध्वंसितपत्रपुष्पान् समीक्ष्य कोपाद्दधिवक्त्रनामा निवारयामास कपिः कपींस्तान् सतैः प्रवृद्धैः परिभर्त्स्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रतिवानरेभ्यः उवाच कांश्चित् परुषाणि धृष्टमसक्तमन्याश्च तलैर्जघान समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कांश्चित् सतैर्मदात् सम्परिवार्य वाक्यैर्बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषम् नखैस्तु दन्तो दशनैर्दशन्तस्तलैश्च पादैश्च समापयन्तः मदात्कपिन्तं कपयः समग्र महावनन्निर्विषयं च चक्रुः इत्यार्षे
श्रीमद्रामायणे सुन्दरकाण्डे 61तमः सर्गः। 62तमः सर्गः। तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवतवानराः अहमावारयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु। अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्गपुनरीदृशम्। अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानराः प्रत्यपूजयन्। पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं यत्र नदीवेगा इव द्रुतं। ते प्रविष्टा मधुवनं पालानाक्रम्य वीर्यतः अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रसवत्फलमाददुः। उत्पत्य च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतशः सक्तान् मधुवने तदा। मधुनिद्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे। केचित् पीत्वापविध्यन्ते मधूनि मधुपिङ्गळाः मधुच्छिष्टेन केचिच्च जग्मुरन्योन्यमुत्कटाः। अपरे वृक्षमूले तु शाखां गृह्य व्यवस्थिताः अत्यर्थञ्च मदग्लानाः पर्णान्यास्तीर्यशेरते। उन्मत्तभूताः प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्ति च तथान्योन्यं स्खलन्ति च तथा परे। केचित् क्ष्वेलां प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत् हरयो मधुना मत्ताः केचित् सुप्ता महीतले। कृत्वा किञ्चिद्धसन्त्यन्ये केचित् कुर्वन्ति चेतरत् कृत्वा किञ्चिद्वदन्त्यन्ये केचित् बुध्यन्ति चेतरत्। येऽप्यत्र मधुपाला स्युः प्रेष्यादधिमुखस्य तु तेऽपि तैर्वानरैर्भीमैः प्रतिषिद्धा दिशो गताः। जानुभिस्तु प्रकृष्टाश्च देवमार्गञ्च दर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः। हनुमता दत्तवरैर्हतं मधुवनं बलात् वयं च जानुभिः कृष्टा देवमार्गञ्च दर्शिताः। ततो दधिमुखः क्रुद्धो वनपस्तत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन्। इहागच्छत गच्छामो वानरान् बलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयम्। श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहसा ययुः। मध्ये चैषां दधिमुखः प्रगृह्य तरसा तरुं समभ्यधावद्वेगेन ते च सर्वे प्लवङ्गमाः। ते शिलाः पादपांश्चापि
पर्वताश्चापि वानराः गृहीत्वाभ्यगमन् क्रुद्धा यत्र ते कपिकुञ्जराः ते स्वामि वचनं वीरा हृदयेष्ववसज्य तत् त्वरया ह्यभ्यधावन्त सालतालशिलायुधाः वृक्षस्थांश्च तलस्थांश्च वानरान् बलदर्पितान् अभ्यक्रामंस्ततो वीराः पालास्तत्र सहस्रशः अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्त वेगेन हनुमत्प्रमुखास्तदा तंसवृक्षं महाबाहुमापतन्तं महाबलम् आर्यकं प्राहरत्तत्र बाहुभ्यां कुपितोऽङ्गदः मदान्धश्च न वेदैनमार्यकोऽयं ममेति सः अथैनं निष्पिपेशाशु वेगवद्वसुधातले सभग्नबाहुरुभुजो विह्वलः शोणितोक्षितः मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः ससमाश्वस्य सहसा संक्रुद्धो राजमातुलः वानरान् वारयामास दण्डेन मधुमोहितान् स कथञ्चिद्विमुक्तस्तैर्वानरैर्वानरर्षभः उवाचैकान्तमाश्रित्य भृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भर्तानु यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे अमर्षि वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं ह्येतत्पार्थिवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः सुहृज्जनान् वध्या ह्येते दुरात्मानो नृपाज्ञापरिभाविनः अमर्षप्रभवो रोषः सफलो नो भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठान् जगतीमाकाशान्निपपातः सन्निपत्य महावीर्यः सर्वैस्तैः परिवारितः हरिर्दधिमुखः पालैः पालानां परमेश्वरः स दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रत्यपीडयत् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 62तमः सर्गः।